वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे अद्य अस्ति 30तमं सत्रम्। अस्मिन् सत्रे वयं पुस्तकस्य 5मम् अध्यायं परिशीलयामः। पुस्तके पृष्ठसङ्ख्या अस्ति 11,100। 11,100तमं पृष्ठं पश्यन्तु। 11,100तमं पृष्ठं पश्यन्तु। 5मः अध्यायः। अध्यायस्य नाम अस्ति विभक्त्यादयः इति। इत्युक्ते विभक्तीनां सम्बन्धे केचन विचाराः उक्ताः सन्ति, ते एव न अन्येपि केचन विषयाः उक्ताः सन्ति। तस्मात् कारणात् विभक्त्यादयः इति अध्यायस्य नामकरणं कृतम् अस्ति। तत्र प्रथमं वाक्यं परिशीलयाम तावत् मम पुत्रः पंडितः भवितव्यः इति माता चिन्तयति। किं चिन्तयति माता? मम पुत्रः पंडितः भवितव्यः। अन्या काचित् माता चिन्तयति मम पुत्रः वीरः भवितव्यः। अन्या चिन्तयति मम पुत्रः राष्ट्रभक्तः भवितव्यः। एतादृशानि वाक्यानि श्रूयन्ते। न केवलं पुत्रस्य विषये, एतादृशानि वाक्यानि। कार्यक्रमस्य आरम्भः समये भवितव्यः। कक्ष्यायाः आरम्भः समये भवितव्यः। एवमेव कक्ष्यायाः समाप्तिः अपि समये भवितव्या। एतादृशानि वाक्यानि श्रूयन्ते। प्रथमं वाक्यं पुनः परिशीलयाम। मम पुत्रः पंडितः भवितव्यः इति माता चिन्तयति। किन्तु मम पुत्रेण पंडितेन भवितव्यम् इति वाक्यरचना स्यात्। तथा एव वाक्यरचना भवेत्। किमर्थम् इति चेत् भवितव्यम् इत्यत्र भावे तव्यत् प्रत्ययः भूधातुः। स च भूधातुः अकर्मकः अस्ति। भावे औत्सर्गिकम् एकवचनं क्लीबत्वं च। भावे प्रयोगः यदा भवति तदा सर्वदापि एकवचनमेव तत्र भवति। लट् लकारेपि वयं जानीमः। छात्रेण स्थातव्यम्, छात्रैः स्थातव्यम्। अथवा लट् लकार रूपं स्वीकुर्मः चेत् छात्रेण स्थीयते, छात्राभ्यां स्थीयते, छात्रैः स्थीयते। सर्वत्रापि एकवचनमेव। तदेकवचनम् औत्सर्गिकम् एकवचनं। तथैव तस्य क्लीबत्वम् उच्यते, नपुंसकत्वम् उच्यते। तस्मात् कारणात् मम पुत्रेण पंडितेन भवितव्यम् इति वाक्यस्य प्रयोगः भवेत्। अत्र कर्ता केनापि प्रत्ययेन न उक्तः इत्यतः तस्मात् नाम पुत्रपदात्
तद्विशेषणात् पंडितपदाच्च तृतीया विभक्तिः। महान् विचारः अस्ति, वयं तावत् पर्यन्तं न गच्छेम। एतत् कर्मणि प्रयोगः न भावे प्रयोगः। सकर्मकधातुः अस्ति चेत् कर्मणि प्रयोगः भवति, अकर्मकधातुः अस्ति चेत् भावे प्रयोगः भवति। भावे प्रयोगे सर्वदापि कर्तृपदस्य तृतीया विभक्तिः भवति। अतः पुत्रेण इत्यभवत्। कीदृशेन भवितव्यं? पंडितेन भवितव्यं। मम पुत्रेण पंडितेन भवितव्यम् इति पंडितशब्दात् अपि तृतीया विभक्तिः। अतः मम पुत्रेण पंडितेन भवितव्यम् इत्येव वाक्यविन्यासः अत्र भवेत्। तादृशेन वाक्यविन्यासेन भवितव्यम् इत्येव वाक्यम् अत्र अस्ति। एवं चेत् मया पूर्वं यद् वाक्यद्वयम् उक्तं तद्विषये किं वक्तव्यं? कार्यक्रमस्य आरम्भः समये भवितव्यः इति न वक्तव्यम्। कार्यक्रमस्य आरम्भेण समये भवितव्यम्। तथैव कक्ष्यायाः समाप्तिः समये भवितव्या न, कक्ष्यायाः समाप्त्या समये भवितव्यम्। एवं प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, त्वया रामः इव पंडितेन भवितव्यम्। माता वदन्ती अस्ति पुत्रं। पुत्रः मूर्खः न, पठन् अस्ति किञ्चित् किञ्चित्। तं माता वदन्ती अस्ति, पश्यतु रामः अस्ति, सः रामः पंडितः अस्ति। त्वया रामः इव पंडितेन भवितव्यम् इति। अत्रापि रामेण इव इति प्रयोक्तव्यम्। त्वया रामेण इव पंडितेन भवितव्यम्। पंडितेन भवितव्यम् इति वाक्यविन्यासः साधुः। विवरणं तु पूर्ववाक्ये उक्तमस्ति। इदमिदानीं पूर्वतने वाक्ये मम पुत्रेण पंडितेन भवितव्यम् इत्यस्मिन् वाक्ये विवरणं सर्वमपि उक्तम् अस्ति। अत्र रामस्य सादृश्यम् उच्यते। उपमानोपमेययोः समानविभक्तिः स्यात्। उपमानम् उपमेयः इति द्वयं यदा उच्यते द्वयोः अपि समाना विभक्तिः भवेत्। अतः उपमानात् रामपदादपि तृतीया एव स्यात्, न तु प्रथमा। अतः शुद्धं वाक्यं त्वया रामेण इव पंडितेन भवितव्यम्। भीमेन इव शूरेण भवितव्यम्। एवं वाक्यं प्रयोक्तव्यम्। ततः अग्रिमं वाक्यमस्ति, अनुजः इव अग्रजाय अपि क्षीरं देहि। भ्रातरः सन्ति गृहे, भगिनी अस्ति, तस्याः एकः अग्रजः अस्ति, एकः अनुजः अस्ति। कदाचित् माता पुत्री वदन्ती अस्ति, भवती द्वयोः कृते अपि क्षीरं ददातु। प्रथमं सा अनुजाय दातुम् उद्युक्ता भवति। तदा माता वदति, अनुजाय इव अग्रजाय अपि क्षीरं देहि। वाक्यं तो अनुजः इव अग्रजाय अपि क्षीरं देहि इति, तथा न वक्तव्यं। शुद्धं वाक्यं मया इदानीम् उच्चारितम्। अनुजाय इव अग्रजाय अपि क्षीरं देहि। अग्रजाय इति चतुर्थी अस्ति, अतः अनुज शब्दात् अपि चतुर्थी स्यात्। यथा स्थितस्य अर्थः तु
अनुजः इव यः अस्ति तस्मै अग्रजाय इति भवितुम् अर्हति। स च अर्थः अत्र न इष्टः। अनुजः यथा अस्ति तथैव अग्रजः अस्ति इति तद् वक्तुं न इष्टम् इदानीम्। अग्रजस्य यथा सम्प्रदानसंज्ञा तथैव अनुजस्य अपि सम्प्रदानसंज्ञा अस्ति। अतः अनुजपदादपि चतुर्थी एव। अतः शुद्धं वाक्यं भवति अनुजाय इव अग्रजाय अपि क्षीरं देहि इति शुद्धं वाक्यम्। अग्रिमं वाक्यं ये दुराचारं कुर्वन्ति तेषां नाशः अवश्यं भाव्यः। नाशः भाव्यः इति अशुद्धप्रयोगः। किमर्थम् इति चेत् शुद्धं रूपं किमिति चेत् नाशेन भाव्यम् इति प्रयोगः उचितः। नाशः भाव्यः न, नाशेन भवितव्यम्। किमर्थम् इति चेत् नाशेन भाव्यम्। भाव्यम् इत्यत्र भावे अवश्य संभावार्थे ण्यत् प्रत्ययः ओरावश्यके इति सूत्रेण। भावे औत्सर्गिकम् एकवचनं क्लीबत्वञ्च पूर्वं यथा उक्तम् अस्ति तथा। अतः भाव्यम् इति रूपं भूधातुः अनन्तरं ण्यत् प्रत्ययः भाव्यम् इति रूपं सिद्धम् अभवत्। केनापि प्रत्ययेन कर्तुः अनुक्तत्वात् तस्मात् तृतीया। कर्तृपदं यदि अस्ति तस्य तृतीया विभक्तिः भवति। अतः नाशेन भाव्यम् इत्येव साधुः प्रयोगः। नाशः भवति इति वाक्यं यदि उच्यते तस्मिन् वाक्ये कर्तृपदं नाशः एव। नाशः भवति कर्तृपदं नाशः इत्येव। भावे प्रयोगे कर्तुः तृतीया विभक्तिः भवति। तन्नाशेन भूयते लट् लकारे। अत्र तु ण्यत् प्रत्ययान्तं रूपं प्रयुक्तमस्ति भाव्यम् इति। अतः नाशेन भाव्यम् इति वाक्यप्रयोगः करणीयः। अग्रिमं वाक्यमस्ति भवन्तः सर्वे एवं कुर्वन्ति चेत् भवताम् उन्नतिः भवितुं न शक्या। भवतां सर्वेषाम् उन्नतिः भवितुं न शक्या। उन्नतिः भवितुं न शक्या अथवा शक्या इति वाक्यम् अशुद्धम्। उन्नत्या भवितुं न शक्यम् इति प्रयोक्तव्यम्। उन्नत्या भवितुं शक्यम् अथवा न शक्यम् एवं वाक्यं प्रयोक्तव्यम्। किमर्थम् इति चेत् शकल् धातोः अत्र भावे यत् प्रत्ययः शकिसहोश्च इति सूत्रेण भावे यत् प्रत्ययः। भावे यत् प्रत्ययस्य विधानात् एकवचनं नपुंसकता च पूर्वतनं वाक्यं स्मरामः औत्सर्गिकम् एकवचनं क्लीबत्वञ्च। अतः शक्यम् इति रूपम्। एतत् शक्यपदं कर्तारं न बोधयति भावे प्रत्ययस्य विधानात्। तुमुन्नन्तमपि कर्तारं न बोधयति भूधातोः अकर्मकत्वात्। केनापि कर्तुः अनुक्तत्वात् न प्रथमा अपि तु तृतीया एव। अतः उन्नत्या इति तृतीयान्तं रूपं सिद्धम् अभवत्। उन्नतिः इति एकवचनं प्रथमा विभक्तिः,
तृतीया विभक्तौ तु उन्नत्या इति रूपं भवति। अतः उन्नत्या भवितुं शक्यम् इति प्रयोगः एव साधुः। उन्नतिः इति स्थाने उन्नत्या इति वक्तव्यं। तथैव शक्या इति यदुक्तमासीत् तस्मिन् स्थाने शक्यम् इति वक्तव्यम्। अतः पूर्णं वाक्यं यदि पुनः वक्तव्यं, भवन्तः सर्वे एवं कुर्वन्ति चेत् भवताम् उन्नत्या भवितुं न शक्यम् इति शुद्धं वाक्यम्। अग्रिमं वाक्यम् अस्ति, शिशुना तेन 10 शब्दाः वक्तुं शक्यन्ते। गृहे जातः शिशुः अस्ति, इदमिदानीम् एकैकं शब्दम् उच्चारयितुं शक्तिं प्राप्तवान् अस्ति। केषाञ्चित् दिनानाम् अनन्तरम् एतद् वाक्यं श्रूयते। शिशुना तेन 10 शब्दाः वक्तुं शक्यन्ते। शब्दाः वक्तुं शक्यन्ते इति वाक्यं साधु एव। पूर्वतनवाक्ये असाधु इत्युक्तमासीत्, इदानीं वदति ग्रन्थकारः शब्दाः वक्तुं शक्यन्ते इति वाक्यं साधु एव। शक्यते इत्यत्र कर्मणि यक् प्रत्ययः, कर्मभूतस्य शब्दाः इत्यस्य शक्यन्ते इत्यत्र अन्वयः। कर्मणः बहुत्वे क्रियापदस्यापि बहुवचनान्तत्वं शक्यन्ते इति। कर्मणि प्रयोगस्य नियमाः अत्र स्मरणीयाः। तिङ् कर्मणः उक्तत्वात् कर्मणः प्रथमा, अतः अत्र शब्दाः इति प्रथमविभक्तिः। अनन्तरं शिशुना तेन 10 शब्दाः, शब्दाः इति प्रथमविभक्तिः, 10 इत्यत्रापि प्रथमविभक्तिः, शिशुना इत्यत्र तु तृतीयाविभक्तिः भवति। अतः शिशुना तेन 10 शब्दाः वक्तुं शक्यन्ते इति वाक्यं सिद्धम् अभवत्। एतद्विषये इतोपि अग्रे उक्तमस्ति, पुनः उक्तमस्ति, स्मारयामि तदा। अग्रिमं वाक्यम्, अध्यापकेन 10 श्लोकान् पाठयितुं शक्यते। 10 श्लोकान् पाठयितुं शक्यते। श्लोकान् पाठयितुं शक्यते इत्यपि वाक्यं शुद्धमेव। पूर्वतनवाक्ये 10 शब्दाः वक्तुं शक्यन्ते, 10 शब्दाः प्रथमविभक्तिः तत्र उक्ता अस्ति। अत्र तु अध्यापकेन 10 श्लोकान् पाठयितुं शक्यते, द्वितीयाविभक्तिः प्रयुक्ता अस्ति। एवमपि वक्तुं शक्यते, एतदपि शुद्धमेव। अत्र श्लोकान् इत्यस्य पाठयितुम् इत्यत्र अन्वयः। श्लोकान् इत्यस्य पाठयितुम् इत्यत्र अन्वयः। बहुवचनान्तेन स्थितस्य श्लोकान् इत्यस्य शक्यते इत्यत्र अनन्वयात् न तस्य बहुवचनान्तत्वेन श्रवणम्। यदि साक्षात् क्रियापदे तस्य अन्वयः भवेत् तर्हि तत्रापि बहुवचनं भवेत्। इदानीं तु अस्य अन्वयः अग्रे यत् तुमुन्नन्तं रूपमस्ति तेन सह अन्वयः भवति। तस्मात् कारणात् प्रकृतवाक्ये शक्यते इत्यत्र भावे यक्, शक्यते इत्येषः अत्र अकर्मकः। षष्ठस्य सप्तमस्य च वाक्यस्य श्रवणात् कदाचित् प्रश्नः भवेत्। षष्ठं वाक्यमस्ति, शिशुना तेन 10 शब्दाः
वक्तुं शक्यन्ते। सप्तमं वाक्यमस्ति अध्यापकेन 10 श्लोकान् पाठयितुं शक्यते। षष्ठस्य सप्तमस्य च वाक्यस्य श्रवणात् कदाचित् प्रश्नः भवेत्। शक्यते इत्यत्र यक् भावे उत कर्मणि इति। यतः षष्ठे वाक्ये कर्मणि यक् दृश्यते, सप्तमे च भावे यक्। एवं तर्हि शकल धातोः यक् भावे उत कर्मणि इति प्रश्नः उत्पन्नः भवति। माधवीय धातुवृत्तौ एवं लिख्यते। विभाषा भावादिकर्मणोः इत्यत्र हरदत्तः यद्यपि शकिः केवलः अकर्मकः। शकल धातुः केवलः यदा भवति तदा सः धातुः अकर्मकः एव। तथापि तुमुन्नन्तवाच्यक्रियाविषयत्वे सकर्मकोऽपि भवति। अग्रे तुमुन्नन्तं रूपम् अस्ति चेत् तस्मिन् अवसरे शकल धातुः सकर्मकः अपि भवति। तथा च कर्मणि लादयोऽपि दृश्यन्ते। अतः कर्मणि लकाराः लादयः सर्वेपि तदानीमपि दृश्यन्ते कर्मणि अपि। अन्यथा तो शकल धातुः अकर्मकः, भावे एव लादयः इति वक्तव्यं। किन्तु तुमुन्नादिकं पुरतः अस्ति चेत् तदा तत्र कर्मणि अपि भवितुम् अर्हति। अयं योगशक्यः अवक्तुं तथा च कर्मणि लादयो दृश्यन्ते। उदाहरणम् अयं योगः शक्यः अवक्तुं। योगः अवक्तुं शक्यः, अवक्तुं शक्यः। वामनः अपि वदति शक्यम् इति रूपं विलिङ्गवचनस्यापि कर्माभिधायां सामान्योपक्रमा इति। अतः शकल धातुः कर्मणि भावे च यकं प्राप्तुम् अर्हति। शक्यम् इति यत् रूपमस्ति तद् रूपं यगन्तं रूपं कर्मणि अपि भवति भावे अपि भवति। श्लोकान् पाठयितुं शक्यते इत्यत्र श्लोकपदस्य तुमुन्नन्तेन सह तुमुन्नन्तपदे अन्वयः। अतः शक्यते इत्यत्र भावे यक्, अतः एव एकवचनम्। शब्दाः वक्तुं शक्यन्ते इत्यत्र कर्मणः शब्दाः इत्यस्य शकल धातौ अन्वयः। तुमुन्नन्तेन सह न, अन्ते धातुः अस्ति, धातुना सह तस्य अन्वयः। अतः कर्मणि यक्, तस्मात् कारणात् शक्यन्ते इति तत्र बहुवचनं प्रयुक्तमस्ति। एवम् उभयतापि प्रयोगः। अतः प्रयत्नः कर्तुं शक्यः, प्रयत्नं कर्तुं शक्यम् इति उभयथा अपि प्रयोगः साधुः एव। मया संस्कृतसेवा कर्तुं शक्या इत्यपि वक्तुं शक्यते। मया संस्कृतसेवां कर्तुं शक्यम् इत्यपि प्रयोक्तुं शक्यते। रूपद्वयमपि प्रयोगद्वयमपि साधु एव। अग्रिमं वाक्यमस्ति कतिचित् दिनेषु अतीतेषु वर्षाकालः सम्प्राप्तः। कथायाः आरम्भः कृतः अस्ति तदा महान् घर्मकालः आसीत्, तदनन्तरं कतिचित् दिनानि गतानि, तदा वर्षाकालः आरब्धः इति लेखकः वक्तुम् इच्छति। तेन वाक्यप्रयोगः कृतः अस्ति
कतिचित् दिनेषु अतीतेषु वर्षाकालः सम्प्राप्तः। कतिचित् दिनेषु इति प्रयोगः अशुद्धः। कतिषुचित् दिनेषु इति वक्तव्यम्। बहूनां मुखात् एतादृशं प्रयोगं शृणोमि। कतिचित् दिनेषु सः आगच्छति, कतिचित् दिनेषु गच्छत्सु संस्कृतस्य विकासः भविष्यति। एतादृशानि वाक्यानि श्रूयन्ते। कतिचित् दिनेषु इति न कतिषुचित् दिनेषु इति। तस्मिन् स्थाने यदि इष्यते कतिपयेषु दिनेषु इति तु रमणीयम्। कतिषुचित् दिनेषु अतीतेषु इत्यत्र कतिपयेषु दिनेषु अतीतेषु इति उच्यते चेत् स च प्रयोगः रमणीयः भवति। इदानीं वाक्यविषये चिन्तयामः। कतिचित् दिनेषु अतीतेषु वर्षाकालः सम्प्राप्तः। दिनेषु इति सप्तम्यन्तं पदं तद् विशेष्यम् अस्ति। तस्य विशेषणभूतं कति इत्येतत् पदं प्रथमान्तम् अस्ति। वयं विशेषणविशेष्यभावस्य नियमं जानीमः। विशेष्यस्य यत् लिङ्गं यद् वचनं या विभक्तिः सा एव विशेषणस्यापि भवेत् इति वयं विशेष सूत्रं नियमं तु जानीमः एव। तस्मात् अत्रापि सप्तमी विभक्तिः स्यादेव। दिनेषु इत्यत्र सप्तमी विभक्तिः अस्ति, तर्हि कतिचित् इति प्रथमा विभक्तिः न वक्तव्या। अत्रापि सप्तमी विभक्तेरेव प्रयोगः करणीयः। कति शब्दः यः अस्ति अग्रे अस्ति नित्यबहुवचनान्तः सः शब्दः। एकवचनं द्विवचनं न भवति। रूपाणि कथं भवन्ति इति चेत् प्रथमा विभक्तौ कति, द्वितीया विभक्तौ अपि कति, तृतीया विभक्तौ कतिभिः, चतुर्थी विभक्तौ पंचमी विभक्तौ च कतिभ्यः, षष्ठी विभक्तौ कतीनां, सप्तमी विभक्तौ तु कतिषु इति रूपं भवति। एतद् स्मरामः। तस्मादपि सप्तमी विभक्तिः स्यादेव कतिशब्दादपि। अतः कतिषुचित्, कतिषुचित् इति सप्तम्यन्तं रूपमेव अत्र संगच्छते। कतिचित् इत्यत्र पदद्वयमस्ति। कतिशब्दः चित् चेति। कतिशब्दः बहुवचनान्तः। सप्तसु विभक्तिषु रूपभेदं प्राप्नोति च। सर्वाणि रूपाणि मया इदानीं श्रावितानि सन्ति। चित् इति तु अव्ययम्। कतिशब्देन सह तस्य अनुप्रयोगः, कतिशब्दस्य विभक्त्यन्तरूपाणि यानि भवन्ति तैः रूपैः सह चिति इति अव्ययस्य प्रयोगः। अनुप्रयोगमात्रेण चिति इत्यस्यैव कतिशब्दस्यापि न अव्ययत्वं। स च शब्दः एव, अतः तस्य रूपाणि तु तथैव भवन्ति एव। अतः दिनेषु इति विशेष्यम् अस्ति चेत् कतिषुचित् दिनेषु इति वक्तव्यम्। षष्ठी विभक्तेः स्मारणम् अत्र कृतं नास्ति, तदपि वक्तुं शक्यते। बहवः वदन्ति कतिचित् दिनानाम् अनन्तरम् अहम् एतत् कार्यं करिष्यामि। कतिचित् दिनानाम् अनन्तरं, तदपि न भवति। तत्रापि दिनानाम् इति षष्ठी विभक्तेः प्रयोगः कृतः अस्ति। अतः कतीनाञ्चित् दिनानाम् अनन्तरम् इत्येव प्रयोगः करणीयः, न तु कतिचित् दिनानाम् अनन्तरम् इति। अग्रिमं वाक्यम्।
तत्रापि कतिशब्दस्य विषयेपि किञ्चित् अस्ति। कतिचन दिनानन्तरं सः उद्योगं प्राप्तवान्। मया उक्तं यदुक्तं तदेव अत्र अस्ति। कतिचन दिनानन्तरम् इति समासः दुष्टः। कतीनाञ्चन दिनानाम् अनन्तरं, कतीनाञ्चन दिनानाम् अनन्तरम् इति प्रयोगः करणीयः। चन शब्दः क्वापि समासम् अनुप्रविशन् न दृष्टः। चन इति शब्दः वा अव्ययं वा तद् यदस्ति तद् कुत्रापि समासम् अनुप्रविशन् न दृष्टः। चिच्चनौ सर्वत्र पृथक् पदे भवतः। पृथगेव यद्यपि मिलित्वा लिख्यते तथापि पृथक् पदे भवतः। अतः अत्र कृतः समासः अनुचितः। व्यस्तप्रयोगः करणीयः। अत्र तु समासः कृतः अस्ति कतिचन दिनानन्तरं। समासः कृतः अस्ति, समासोऽपि न करणीयः। समासः न करणीयः इति कृत्वा कतिचित् दिनानाम् अनन्तरम् इत्यपि न वक्तव्यम्। कतीनाञ्चित् दिनानाम् अनन्तरम् इत्येव वाक्यप्रयोगः करणीयः। व्यस्तप्रयोगः करणीयः। कति शब्दात् दिनशब्दात् च षष्ठी विभक्तिः योजनीया। अतः कतीनाञ्चित् अथवा कतीनाञ्चन दिनानाम् अनन्तरम् इति वक्तव्यम्। कतिपय दिनानन्तरम् इति प्रयोगः पूर्वोक्ते स्थले युज्यते तराम्। अहम् एतमेव अर्थं वक्तुम् इच्छामि, समासमपि कर्तुम् इच्छामि इति यदि कश्चन वदति तदर्थमपि मार्गः दर्श्यते। कतिपय दिनानन्तरम् इति प्रयोगः क्रियताम्। तद् भवितुम् अर्हति। कतिपय दिनानन्तरम् इति भवितुम् अर्हति। अग्रिमं वाक्यं। केषाञ्चित् दिनानन्तरं सः नगरात् प्रत्यागतः। केषाञ्चित् दिनानन्तरम्। अत्रापि केषाञ्चित् दिनानन्तरम् इति प्रयोगः अनुचितः। केषाञ्चित् दिनानाम् अनन्तरम् इति प्रयोगः कर्तव्यः। व्यस्तः प्रयोगः एव। केषाञ्चित् दिनानाम् अनन्तरम् इति प्रयोगः कर्तव्यः। दिनानन्तरयोः अत्र समासः कृतः, स च तत्पुरुषसमासः। केषाञ्चित् इत्येतस्य अन्वयः दिनपदेन इष्यते। तस्य समासे एकदेशभूतत्वात् तत्र अन्वयः न संभवति। तस्मात् व्यस्तप्रयोगः एव केषाञ्चित् दिनानाम् अनन्तरम् इति व्यस्तप्रयोगः एव शुद्धः। समस्तप्रयोगः अशुद्धः भवति। 14,100 पृष्ठम्, अग्रिमं पृष्ठम्। तत्र प्रथमं वाक्यमस्ति, सुप्रसिद्धं वाक्यं। मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं। सर्वेपि वयं गायामः एव। लोकहितं मम करणीयं। मम करणीयम् इति कथं संभवति? मया करणीयम् इति वक्तव्यं खलु इति प्रश्नः भवितुम् अर्हति। मम करणीयम् इति प्रयोगः न अशास्त्रीयः, शास्त्रीयः एव प्रयोगः। तव्यत् प्रत्ययः कृत्येषु अन्यतमः। अत्र तो करणीयम् इत्यत्र अनियर् प्रत्ययः अस्ति। तव्यत् प्रत्ययः कृत्येषु अन्यतमः। कृत्यप्रत्ययाः इति केचन सन्ति। कृत्प्रत्ययेषु एव केषुचित् प्रत्ययानां कृत्यप्रत्ययः इति नाम अस्ति। अतः कृत्यानां कर्तरि वा
इति सूत्रेण कर्तुः षष्ठी विभक्तिः विहिता अस्ति विकल्पेन। अतः मम करणीयम् इति वाक्यं। मम करणीयं, मम इत्यत्र षष्ठी विभक्तिः उक्ता अस्ति। केन सूत्रेण इति चेत् कृत्यानां कर्तरि वा। करणीयम् इत्यत्र अनियर् प्रत्ययः अस्ति, सच प्रत्ययः कृत्य प्रत्ययः अस्ति, तस्मात् कारणात् षष्ठी विभक्तिः। षष्ठी अभावे विकल्पेन षष्ठी विभक्तिः उक्ता अस्ति। यदि षष्ठी विभक्तिः न भवति तर्हि तु तृतीया स्यादेव। कर्तृकरणयोः तृतीया इति सूत्रेण कर्तुः तृतीया विभक्तिः भवति एव। अतः मया करणीयं, मम करणीयम् इति उभयमपि शुद्धमेव। एतद् कार्यं मम करणीयम्, एतद् कार्यं मया करणीयं। किमपि कर्तव्यमस्ति, एतद् मम कर्तव्यम्, एतद् मया कर्तव्यम्, उभयमपि साधु एव। अग्रिमं वाक्यं परिशीलयामः। आचार्य आशीः प्रार्थये। छात्रः आचार्यस्य समीपम् आगत्य निवेदनं कुर्वन् अस्ति, हे आचार्य आशीः प्रार्थये। आशीः प्रार्थये इति वाक्यं दोषाय। आशिषं प्रार्थये इति प्रयोक्तव्यम्। किमर्थम्? आशिस् शब्दः, आशीः, आशिषौ, आशिषः, आशिषम्, आशिषौ, आशिषः। द्वितीया विभक्तौ एकवचनरूपं भवति, आशिषम् इति भवति। आशिस् शब्दः सकारान्तः स्त्रीलिङ्गः। एतस्मात् द्वितीयैकवचने कृते आशिषम् इति, बहुवचने कृते आशिषः इति च रूपं सिद्धं भवति। ईकारान्तभ्रमेण आशीस् शब्दः नदी शब्दः इव ईकारान्त शब्दः इति भ्रमेण आशीः कामयिता इत्यादौ समासे आशीः इति दर्शनात् एकं तु ईकारान्त शब्दस्य भ्रमः, द्वितीयं तु आशीः कामयिता इति प्रसिद्ध समास। उदाहरणरूपेण आशीः कामयिता इति प्रयोगः अस्ति, स च प्रयोगः श्रुतः अस्ति। अतः तादृशकारणात् आशीः इति द्वितीया विभक्त्यन्तम् इति भ्रान्त्या, पुस्तके अत्र द्विवचनान्तः इति भ्रान्त्या इत्यस्ति। द्विवचनान्तः इति न मुद्रणदोषः, द्वितीया विभक्त्यन्तः इति भ्रान्त्या प्रयोगः क्रियते कैश्चित्। तस्य परिहारः करणीयः। तस्मात् कारणात् शिष्यः आचार्यस्य समीपम् आगत्य अहम् आशिषं प्रार्थये इति निवेदयति। एवं वाक्यप्रयोगः करणीयः। एतावता अद्यतनं पाठं समापयामि। नमो नमः।